सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सर्वश्रेष्ठा गुरुदक्षिणा। किञ्चन गुरुकुलं, तत्र बहवः विद्यार्थिनः पठन्ति। विद्याभ्यासं समाप्य निर्गमनसमये ते गुरुं पृच्छन्ति स्म, आचार्य, गुरुदक्षिणारूपेण किं देयम् इति। गुरुः वदति स्म, यत् अधीतं तस्य सम्यक् अनुष्ठानं क्रियताम्। स्वावलम्बितया जीवनं कृत्वा वर्षाभ्यन्तरे यत् सम्पाद्येत तत्र कश्चन भागः दीयताम् इति। विद्यार्थिनः गृहं प्रतिगत्य वर्षाभ्यन्तरे यथाशक्ति धनं सम्पाद्य तत्र कञ्चित् भागं गुरवे श्रद्धया समर्पयन्ति स्म। कदाचित् कश्चन तेजस्वी बालः गुरुकुलम् आगतवान्। तीक्ष्णमतिः सः अल्पे एव काले गुरोः प्रियः अभवत्। गुरुः अपि तं वात्सल्येन अपाठयत्। विद्याभ्यासं परिसमाप्य प्रतिगमनसमये अन्ये शिष्याः इव सः अपि गुरुम् अपृच्छत्, आचार्यवर्य, गुरुदक्षिणात्वेन मया किं देयम्? गुरुः यथापूर्वम् उत्तरम् अयच्छत्। शिष्यः ततः निर्गतः। ततः वर्षाभ्यन्तरे दशाभिः सह प्रत्यागत्य सः गुरुम् अवदत्, आचार्यवर्य, मया गुरुदक्षिणां दातुम् आगतम् इति। महतः सन्तोषस्य विषयः गुरुः अवदत्। एते एव गुरुदक्षिणात्वेन अर्प्यन्ते मया, शिष्यः अवदत्। किमर्थं तथा? गुरुः आश्चर्येण अपृच्छत्। गुरुवर्य, भवता यत् अध्यापितं तत् यथाशक्ति अध्यापितं मया, तस्मात् एते भवच्शिष्यार्हतां गताः सन्ति। इतः परं भवान् एतान् अध्याप्य सन्मार्गगामिनः कुर्यात् इति प्रार्थये इति विनयेन नमस्कृत्य अवदत् शिष्यः। तं साभिमानं पश्यन् गुरुः अवदत्, साधु शिष्योत्तमा, साधु, भवता सर्वश्रेष्ठा एव गुरुदक्षिणा अर्पिता। यत् मया अध्यापितं तत् सम्यक् अवगत्य योग्येन एव क्रमेण तस्य आचरणमपि त्वया कृतं। तव आचरणम् अपि सर्वश्रेष्ठम्, अतः एव त्वम् अपि मम शिष्येषु सर्वश्रेष्ठः इति।